श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशाध्याये गीतासारे अष्टादशश्लोकपारायणं करिष्ये। अर्जुन उवाच निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयानुपश्यामि हत्वा स्वजनमाहवे। श्रीभगवानुवाच योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्धो समो भूत्वा समत्वं योग उच्यते। कर्मेन्द्रियाणि संयम्य मया ययास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। श्रद्धावान् लभते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति मचिरेणाधिगच्छति। यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः। मुक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। अग्निर्ज्योतिरः शुक्ला षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः समाव्यवसितो हि सः। यो मामज मनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते। मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैर सर्वभूतेषु यस्य मामेति पाण्डव। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्चान्तिरनन्तरं। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यद्ज्ञानं मतं मम मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्वैतान् ब्रह्मभूयाय कल्पते। निर्माणमोहा जितसङ्गदोष आध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्तमूढाः पदमव्ययं तत् मुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं। मनः प्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धि रीत्येतत् तपोमानसमुच्यते। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। गीतासारमिदं पुण्यं यः पठेत् सुसमाहितः विष्णुलोकमवाप्नोति भयशोकविनाशनम्। इत्यष्टादश श्लोकी गीता समाप्तम्।